बालारविद्युतिमिन्दुकिरीटां तुङ्गकुचां नयनत्रयुक्तां स्मेरमुखीं वरदाङ्कुशपाशां भीतिकरां प्रभजे भुवनेशी। सिन्दूरारुणविग्रहां त्रिनयनां माणिक्यमौलिस्फुरत् तारानायकशेखरां स्मितमुखी मापीनवक्षोरुहां पाणिभ्यामलिपूर्णरत्नचषकं संबिभ्रतीं शाश्वतीं सौम्यारत्नघटस्थमध्यचरणं ध्यायेत् परामम्बिकाम्। श्यामाङ्गीं शशिशेखरां निजकरैर्नीतं च रक्तोत्पलं रत्नाढ्यं चषकं गुणं भयहरं संबिभ्रतीं शाश्वतीं मुक्ताहारलसत्पयोधरनतां नेत्रत्रयोल्लासिनीं वन्देऽहं सुरपूजितां हरवधू रक्तारविन्दस्थिताम्। उद्यच्चन्द्रसहस्ररश्मिसदृशीं वह्निन्दुसूर्येक्षणां माद्यासिन्धुविघूर्णितीक्ष्णयुगां वीणारवत्याकुलां मालापुस्तकसिन्धुपात्रकमलं दोर्भिवहन्तीं मुदा ध्यायेऽहं भुवनेश्वरी शवगतां सर्वादिदेवे स्तुताम्। सरोजनयनां चलत्कनककुण्डलां शैशवीं धनुजभवटीकरामुदितसूर्यकोटिप्रभां शशाङ्ककृतशेखरां च वशरीरसंस्थां शिवां स्मरामि भुवनेश्वरीं विमुखवागमुखस्तम्भिनीम्। वीणावादनतत्परां त्रिनयनां त्रैलोक्यरक्षापरां माध्वीपानपरायणां शवगतां मन्दस्मितां चिन्मयीं मायामेजविभूषितां शशिकलां चूडां लसत्कुण्डलां ध्यायेऽहं भुवनेश्वरीं भगवतीं शैव्येन सम्पूजितां बन्धुकामां त्रिनयनयुतां भग्नचन्द्रार्धमौलिं दोर्भ्यां पूर्णविवेत्मणिभिरत्नपात्रवहन्तीं पद्मां सौम्यमुरुगजयुगां स्मेरवक्त्रेन्दुबिम्बां ध्यायेत् देवीं धृतमणिघट प्रोलसंसव्यपादां ध्यायेत् देवीं धृतमणिघट प्रोलसंसव्यपादाम्।